नमस्ते प्रिय प्रेक्षक अत्र कल्याणवर्मणा विरचितात् सारावली नाम ग्रन्थात् एकोनविंशतितम अध्यायात् समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। सप्तमभे सप्तखगैः सर्वं नाशं प्रयाति भावफलम् एवं रन्ध्रगृहस्थैः आयुस्सौख्यान्नपानहीनश्च। अत्र श्लोकस्य सारांशश्च यदि सप्तग्रहाः सप्तमभावे अथवा अष्टमभावे वर्तन्ते तर्हि सप्तम अष्टमभावैः चिन्तिताः भावाः विनश्यन्ति इति आचार्यः वदति। सप्तमभावः इत्यतः विवाहमदनालोकभार्याभर्तृसमागमः शय्या स्त्रीसत्त्वनष्टार्थमैथुन्यानि सप्तमात् തെറ്റാണ്. വിവാഹः മദനം ഭാര്യാഭർത്തൃസമാഗമः अथवा गमनागमनं शय्या भार्यागृहं नष्टार्थम् एतानि सप्तमभावेन विचिन्तयेत्। अतः यदि सप्तग्रहाः सप्तमभावे वर्तन्ते तर्हि सप्तमभावचिन्तनीयानि भावानि ध्रुवं नश्येयुः इति एव आचार्यः वदति। इत्थं च अष्टमभावः कः भवति? अष्टमभावेन सर्वप्रणाशः विपदोपवादः हेतुप्रदेशो मरणस्य दासाः मठादिकं वेश्मगदाश्च विघ्नाः विचिन्तनीया पुनरष्टमेन। सर्वप्रणाशः मरणं मठं दासजनाः भृत्याः एते सर्वे अपि अष्टमभावेन चिन्त्यं भवति। यतः सप्तग्रहाः यदि अष्टमभावे वर्तन्ते तर्हि अष्टमभाव तदुक्त भावानां नाशं कुर्वन्ति इति आचार्यः स्पष्टतया विशदीकरोति। धन्यवादः।